नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सभासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादीनानास्वरूपैः सदा भक्तकार्योद्यातायार्तिहन्त्रे विद्यात्रादिसगस्थितित्वसकत्रे गदाशङ्खपद्मा गृहस्थायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नताः स्मो नताः स्मः। नमो दैत्यसन्तापितान् मर्त्यदुःखा चलध्वंसदभ्योलये विष्णवे ते भुजङ्गेश तल्पेश यानायार्कचन्द्र द्विनेत्राय तस्मै नताः स्मो नताः स्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रम् एतत् पठेन्नरः स कदाचित् न सङ्कष्टैः पीड्यते कृपया हरेः इति पद्मपुराणे पृथुनारदसंवादे सङ्कष्टनाशन विष्णुस्तोत्रम्।